श्वो हतसारथि अभ्यधावदतां देवीं खड्गजपधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफारनृपनन्दना ततो जग्राह शूलं सवोवादलोचनः चिक्षेपततस्तत्र भद्रकाया महासुरः जाज्वल्यमानं तेजोभिर्विविम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तेन तच्छतधानीतं शूलं स च महासुरः हते तस्मिन् महावीर्ये महिषश्च जलोपदो आदगागजारूढश्चामरस्थिरशान्तरः सोऽपि शक्तिं मोदार्थदेव्यास्तामम्बिकाधृतम् हुङ्काराभिहता भूमौ पादयामास निष्प्रभाम् भग्नां शक्तिर्निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेपजामलशूलं बाणैस्तदभिसाक्षिणो ततः सिंहः समुत्पद्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युद्धे देवोच्चैस्त्रिदशारिणा युध्यमानो दशतोदुष्पानामहीङ्गदौ यूथादेवि संरब्धौ प्रहारे निदावैः ततो वेगात्समुत्पद्य निपत्य च मृगारिणा करप्रहारेण शिरस्तामस्य पृथक्कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितवैश्चैव वरानश्च निपातितः देवी क्रुद्धागदापादैश्चूर्णयामास चोच्छदम् भाष्कलं भिद्यभावेन बाणैस्ताम्रं तथान्थकम् उग्रास्यमुग्रवीर्यं च तथैव च महानम् त्रिनेत्राजत्रिशूलेन दधान परमेश्वरी बिडालस्यासि नाकायामास वैशिरः दुर्धरं दुर्मुखं चोभो शिरेर्निज्ञेयमक्षयम् एवं संक्षीयमाने दुःस्वसैन्ये महिषासुरः माहिषेण स्वरूपेण दासयामास दाङ्गणान् कांशितुण्डप्रहारेण घुरैक्षेपैस्तथापरान् लाङ्गूलिताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान् नावेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि गोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुजांश्चिक्षेपतननाद च वेगभ्रमणविक्षुण्णामहीतस्य विशीर्यता लाङ्गूलेन हतश्चाब्धिः प्लावयामास सर्वतः धृतशृङ्गभिभिन्नाश्च खण्डखण्डय्ययुग्मनाः श्वासायास्ताः शतसोऽधिपेतुर्नभसोऽचलाः इति क्रोधसमात्मातमापतन्तमहासुरम् दृष्ट्वा सा चण्डिका कोपं तद्वधारयदाकरोत् साक्ष्यत्वादस्य वैपाशं दम्भबन्धमहासुरम् तत्याजमाहिषं रूपं सोऽपि बद्धो महामुखे ततः सिंहो भवत्सद्यो यावत् तस्याम्बिकाशिरः छिलत्यदावत्पुरुषः खड्गपाणिर्दृश्यत तत एवाशु पुरुषं देवीच्छेदसायकैः तं खड्गजर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं च कर्षजगञ्च च कर्षदस्तु करं देवी खड्गेन निरगन्तता ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम् ततः क्रुद्धा जगन्माता चण्डिका बाणमुत्तमम् पपो पुनः पुनश्चैव दहासारुणलोचना ननर्दजासुरः सोऽपि बलवीर्यमदोत्थतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ति शरोत्करैः उवाचदं मदो
प्रोद्धूतमुखरागाकुलाक्षरम् शेर्युवाच गर्ज गर्ज क्षणं मूढमधुयावत्पिबाम्यहम् मया त्रयहते त्रैलगर्जिष्यन्त्यासु देवताः ऋषिरुवाच एवमुखा समुत्पत्य सारूढातमहासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमदाडयतो ततः सोऽविपदाक्रान्तस्तया निजमुखात् तदा अर्थनिष्क्रान्त एवासीदेव्या वीर्येण संवृतः अर्थनिष्क्रान्त एवासो युध्यमानो महासुरः तया महासिना देव्या शिरस्थित्वा निपातितः ततो हाहार्गं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षञ्जगरञ्जगुः सकला देवतागणाः तुष्टुमुस्तां सुरा देवीं साहित्ये महर्षिभिः जगुर्गन्धर्वपदयो नृष्टाप्सरोगणाः। श्री मार्कण्डेय पुराणे सूर्यधारणिके मन्वन्तरे श्रीदेवी महात्म्ये श्रीजगदम्बार्पणमस्तु। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारि मले च देव्या तान् तुष्टुमुः प्रणयनं ऋषिरोधां साभिप्रहर्षपुलकोद्गमदारुदेहाः देव्याया जगदात्मशक्त्या निःशेषेण गणशक्तिसमूहमोद्या तामम्बिकामखिलदेव महर्षिपूज्यां भक्त्या तास्मविदधातु शुभानिसानः यस्याः प्रभावमुदलं भगवानन्दो ब्रह्माहरश्च नैवक्तुमलमलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभवयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भुवनेश्वरलक्ष्मी पापात्मनां मृतधियां हृदयेषु बुद्धिः श्रद्धा सदाङ्कुलया प्रभवसदलया परिपालय देवी विश्वं किं वर्णयामि तव रूपतिर्यमेतत् किञ्चावीर्यमसुरक्षयकारि भूरि किं चाहमेषु चलितानि समाधियानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणाविदोषैः प्रज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगतं शभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरदासमुदीर्णेन प्रतिप्रयातु सकलेषु मखेषु देवी स्वाहा शिवै पिरुगणस्य चतुर्थिः चतुर्जाग्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्मोऽभ्यस्य सूर्यतेन्द्रियतत्मसारैः मोक्षार्थिभिर्मुनिभिरस्त समस्तदोषैर्विद्यासि सा भगवती परमाहि देवी शब्दात्मिका सुविमलर्गिजुषा निधानमुद्गीतरम्यपदपाठवता च साम्ना देवी त्रयी भगवती भवभावनाय वार्तासि सर्वजगतां परमाद्यहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागररौरसङ्गा श्रीकैटभारिहृदयेकग्रताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईशत्सहस्रमलं परिपूर्णचन्द्रबिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहलादविवक्त्रं विलोक्य सहसा विशालसूरयः दृष्ट्वा तु देवि कुपितं भृगुटीकरानुद्यच्छशाङ्गसदृशच्छयन्न सद्यः प्राणान् मुमोच महिषस्ततदेव चित्रब्रह्मैर्जीव्यते हि कुपितां जगदर्शनेन देवि प्रसीद परमा भवति भवाय सत्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदसुदेव जयस्तमेतन्नीलमलं सुविपुलं महिषासुरस्य ये सम्मदा जनपदेषु धनानि तेषां येषांसि धर्मवर्गः धन्यास एव निभृत्यदा सदा विजयदा भवति प्रसन्ना धर्म्यानि देवि सकला सदैव कर्माण्यत्यादुः प्रतिदिनं
सुकृति करोति स्वर्गं प्रयाति ततो भवति प्रसादाल्लोकत्रये फलदाननुदेवेन दुर्गे श्रुताः भीतिमशेषजन्तो स्वस्थैः श्रुतामतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणीत्वदन्या सर्वोपकारकराचित्ता एभिर्हदैर्जगतुपैति सुखं दधैते कुर्वन्तु नामनरकाय पापम् सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्पेति नो न महितान् विनिहंसि देवी दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरान् ऋषयप्रहिणोषि शस्त्रम् लोकान् प्रयान्ति रिपोभिशस्त्रवोत्थं मतिर्भवति तेष्वहितेषु साध्वी खड्गप्रभानिकरस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणाम् यन्नागता विलयं शुभनिन्दुखण्डयोग्यानन्दमविलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च मन्द्रहृतदेव पराक्रमाणां वैश्वपि प्रकटितैव दया त्वयेत्थम् केनोपमाभवतु तेस्य पराक्रमस्य रूपं च शत्रुभयहार्यतिहारिपुत्रः चित्ते कृपासमन्निष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं स्वया समरमूर्धनि देवि हत्वा नीतादिवं रिपुवाय भयमप्यपानपस्मानमन्मथसुरारिभवन् नमस्ते शूलेन पाहि देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन मम पाहि यापच्यानि स्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चाद्यन्तघोराणि मास्तुताभुवम् खड्गशूलकधारीणि यानि राष्ट्राणि ते प्रिये करपल्लवसङ्गीतैरस्मान् रक्ष सर्वतः ऋषिर्वाच एवं सुधासुरे दिव्ये कुसुमे नन्दनोत्फलैः अर्चितानगदाहारी तथा गन्धालेपनैः भक्त्या सहस्रैर्दिव्ये धूपैः सुधोपिता राह प्रसाद सुमुखे समस्तान् प्रणतासुरान् देवमाता वेदान्तृता सर्वे यदस्मत्तोऽभिवाञ्छितम् देवा ऊचुः भगवत्यागतं सर्वं न किञ्चिदवशिष्यते यदयं निहतशत्रुरस्माकं महेशासुरः यदि चापि वरोदे यस्त्वयास्माकं महेश्वरी संस्कृता तनो हिंसेता परापरः यश्च मन्यस्तवेति स्वां स्तोष्यत्यबलाने तस्य विद्यार्थिभिर्भवेदनराजसम्पदां वृद्धये पत्प्रसन्नाकं भवेथा सर्वदाम्बिके ऋषिर्वाच इति प्रसादिता देवैर्जगतोत्थे तथात्मनः तथेत्युक्त्वा भद्रकाली भूवानरहिताम् इत्येतत्कथितं भूवसम्भूतायथा पुरा देवी देव शरीरेभ्यो जगत्रयहितैषिणी पुनश्च गौरी देहात् सा समुद्भूतायथा भवत् वधाय दुष्टदैत्यानां तथा शुभनिशुभयोः रक्षणाय लोकानां देवानाम् उपकारिणे तच्छृणुष्व मयाख्यातथयामे स्वस्ति श्रीमार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये वृक्षप्रादिस्तुतिर्नाम चतुर्थः श्रीजगदम्बार्पणमस्तु। ओम क्लीं ऋषिर्वाच पुरा शुम्भनिशुम्भाभ्यां सुदीपतेः त्रैलोक्यं च भागाश्चतुर्नावदबलाश्रयात् तावेव सूर्यतां तद्वदधिकारं दधैन्दवम् कौयेन मधयाम्यं च चक्राये वरुणस्य
चक्रतुर्मन्यकर्म ततो देवा निर्भूता भ्रष्टराज्याः पराजिताः यदाधिकाराः सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्य पराजिताम् तयास्माकमरोदतोषासुराः भवतां नाशयिष्यामि तत्क्षणात् परमात्मनः इति कृत्वा मतिन्देवाहिमवन्तन्महेश्वरम् जग्मुस्तत्र ततो वेगे विष्णुमायानुपृष्टुः देवावूचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणदास्पदाम् रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्ररूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतामृत्यै सिद्ध्यै नमो नमः नैऋत्यै भूभुरालक्ष्म्यै सर्वाण्यै नमो नमः दुर्गायै दुर्गभारायै सारायै सर्वकार्यै ख्यातिर्धै कृष्णायै भूरायै सततं नमः अतिसौम्यादिरौद्रायै नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायै शक्तिदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेऽभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्वधायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु सृष्टारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु सदारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु आदिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्थितिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां भूतेषु तमस्तस्यै नमो नमः
स्थिता जगत् नमस्तस्यै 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 नमो नमः सुदासै पूर्वमभीष्ट संशया तथा सुरेन्द्रनेश्वरेन्द्रा करोदुदानशुभहेतुरीश्वरी शुभानि भद्राणि हेन्दुदापदः यासां प्रदञ्चोद्धरेतिरस्माभिरीशान् सुरे नमस्यते याजश्रुताक्षणमेव हन्तिनः सर्वातो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवाभियुक्तानां देवानां तत्र पार्वती साधुभ्यायो वेदाभ्यां प्रबन्धना सा प्रवीतां सां शुभ्रो भवद्भिस्तोयदेत्रगा शरीरकोशदश्चास्या समुद्भूता विवेशिवा स्तोत्रं ममैतत्क्रियते शुभवैद्यैराकृतैः देवैः समेतैः सपदैः शुभेन पराजितैः श्रीरकोशाद्यन्तस्याः पार्वत्या विसृताम्बिका कौशिकीति समस्तेषु लोकेषु गीयते तस्यामिदगतायां कृष्णाभो सा पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्शन्नो मुण्डश्चतुर्भ्यो शुम्भयोः ताभ्यां शुम्भायाख्याता सातीव सुमनोहरा काप्यास्ते श्रीमहाराधायन्ती हिमाचलम् नैव तादृग्वरिद्रोमकृष्णङ्गेन चिदुत्तमम् ध्यायतां काप्यसो देवी गृह्यतां चासुरेश्वरा श्रीरत्नमतिजातवङ्गीद्योदयन्तीति शस्विषा साधुनिष्ठति दैत्येन्द्रतां भवान् नष्टुमर्हति यानि रत्नानि मयोगजाश्वादीनि वै प्रभो त्रैलोक्येन समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजातदनुष्ठायं तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तमेव तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीत् वेदोऽद्भुतं निधिदेशमहापद्मः समानीतो गणेश्वरात् किञ्चिदलिमेदोजाधिर्मालां लालमङ्गजां छत्रं देवारुणङ्गे हेमानस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदानामशक्तिः शत्वया हृदा भागसलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्जाताश्च समस्ता रत्नजातयः बन्धिरपि लोतुभ्यवक्किशो येजवाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते श्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिसुवाच यशम्येत्यवचः शुम्भः सतता शरणमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्यामासुरम् इति चेदितवक्तव्यासा गत्वा वचनात्ममा यथा चाख्येति सम्प्रीत्या तथा कार्यं मया लघु तत्र गत्वा यत्रास्ते शैलोदेशेति शोभने तां च देवीं ततः प्राश्लक्ष्णं मथुरया गिरा दूतोवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन तत्सकाशयागतः अव्याहताग्नः सर्वासु यः सदा देवयोनिषो निर्जिताखिलदैत्यादिस्सयलाः शृणुष्व ततो मम त्रैलोक्यमखिलं मम देवावशानुकाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्येव रत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृतं देवेन्द्रवाहनं क्षीरोदमसरोद्भूतमश्वरत्नं ममामरैः उच्चैश्रवसंज्ञं तत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु उर्वगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतान् वां देवि लोके मन्यामहे वयम् सास्ममस्मानुभागच्छयतो रत्नभुजो वयम् वां वां वानजं वामि निशुम्भमुरुविक्रमम् भजतु रञ्जन्तिलाभाङ्गि रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात्
तद्बुद्ध्या समालोच्यवत्परिग्रहताम्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान् तस्मिदा जगौ दुर्गा भगवती भद्रायै दन्धार्ये जगतो देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किन्पत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथम् श्रूयतामल्पमुच्छित्वा प्रतिज्ञा जागृता पुरा यो वाञ्छयति सङ्ग्रामे यो मे दर्पं व्यवोहति यो मे प्रतिफलो लोके स मे भक्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः मां जित्वा किञ्चिरेणाद्रवाणिं गृह्णातु मे प्रभु दूत उवाच अवनिर्तासि वैवं त्वं देवि ब्रूहिमाग्रतः त्रैलोक्येकः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषां दैत्यानां सर्वे देवानवयुषि तिष्ठन्ति सम्मुखे देवि किं पुनः श्रीत्वमेकिका इन्द्राद्याः सका देवास्त्वस्थुर्येषां संयुगे शुम्भादीनां खन्देषां श्रीप्रयास्यसि सन्मुखम् सात्वं गच्छ मयेवोक्तापार्श्वं शुम्भनिशुम्भयोः एषा कर्षनिर्धूतगौरवामागमिष्यसि देव्युवाच एवमेतत्पदी शुम्भो निशुम्भश्चापि तादृशः किं करोमि प्रतिज्ञामेतनालोचितापुरः सत्त्वं गच्छ मयोक्तं देते तत्सर्वमारुतः तदा यक्ष्वासुरेन्द्राय सचयुक्तमरोजत स्वस्ति श्रीमार्कण्डेय पुराणे सूर्यसावृणिके मन्वन्तरे श्रीदेवी माहात्म्ये देव्या दूतसंवादो नाम पञ्चमः श्रीजगदम्बार्पणमस्तु। नमश्चण्डिकायै ओम ऋषिरुवाच इत्याकर्ण्यवचो देव्या सुदूतो वर्षवोरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्य सुरगाटतः सक्रोधः प्राह दैत्यानामिमं धूम्रलोचनम् हे धूम्रलोचना शुत्वसुसैन्यपरिवारितः तामानयवादुषां केशाकर्षणविपुलाम् तत्परित्राणकश्चिद्योतिष्ठते परः सहन्द्रभ्यो भवामीशो गन्धर्वमेव वा ऋषिरुवाच तेनाज्ञप्तस्ततश्शीघ्रं सुदैत्यो धूम्रलोचनः पृतस्य सहस्राणां सुराणां धृतययौ सदृशो देवीं दुहिनाचलसंस्थितां जगादोत्ते प्रयाहीति मूलं शुम्भनिशुम्भयोः प्रीत्याद्य भवति बर्हतामुपैष्यति ततो बलानयामेषा केशाकर्षणविफला देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंहृतः बलानिर्मावेयं ततः किं ते करोम्यहम् ऋषिरुवाच इत्युक्तसो व्यधावतामसुरो धूम्रलोचनः हुङ्गारेण तपःसादाकाराम्बिका ततः हतकृतं महासैन्यमसुराणां तथाम्बिका पवर्षसायकैस्तीक्ष्णैः तथा शक्त्यपरश्वतैः ततो कोपात्कृत्पानादं सुभैरवम् पपातासुरसेनायां सिंहो देव्या स्ववाहनः काञ्चित्कलप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्यारेणान्यान् महासुरान् केषाञ्चित् पालयामास नखैः कोष्ठानि केसरी तथा दलप्रहारेण यासि कृतवान् प्रथमः विच्छिन्नबाहुशिरसः कृतास्तेन तावरे पपोजरुधिरमोष्ठादन्येषां धृतकेसरः क्षणेन ततं सर्वं क्षयन्नेकं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना शुत्वा तमसं देव्या निहतं धूम्रलोचनं बलं च क्षीरं कृत्स्नं देवी केसरिणातः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास ततो चण्डमुण्डौ महासुरौ हे चण्डहेरुण्डबले बहुभिर्परिवारौ तत्र गच्छत गत्वा दशासमानीयतान् लघु केशेष्वाकृष्य पद्भावायिवः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हदायां दुष्टायां सिंहे निपातिते शीघ्रमागम्यतामद्बाहेवादाम्बिका। स्वस्ति श्रीमार्कण्डेय पुराणे
षष्ठवर्गे मन्वन्तरे श्रीदेवी महात्म्ये षष्ठः श्रीजगदम्बार्पणमस्तु।